वागर्थाविव संपृक्तौ वागर्थ प्रतिपत्तये जगतः पितरौ वंदे पार्वती परमेश्वरौ। सर्वेभ्यः नमः। ह्यः एतदुक्तमासीत्, भवान् हिमालयं गच्छतु, तत्र कदाचित् भगवतः शंकरस्य पादन्यासं पश्यति चेत् अवश्यं तत्र प्रदक्षिणीकरोतु इति उक्तवान् अस्ति यक्षः मेघं प्रति। अनन्तरं सः वदति अस्मिन् श्लोके, शब्दायन्ते मधुरमनिलैः कीचकाः पूर्यमाणाः संसक्ताभिस्त्रिपुरविजयो गीयते किन्नरीभिः निर्घ्रादीते मुरज इव चेत् कंदरेषु ध्वनिः स्यात् संगीतार्थो ननु पशुपतेः तत्र भावी समग्रः। शब्दायन्ते मधुरम अनिलैः कीचकाः पूर्यमाणाः संसक्ताभिः त्रिपुरविजयः गीयते किन्नरीभिः निर्घ्रादी ते मुरजः इव चेत् कंदरेषु ध्वनिः स्यात् संगीतार्थः ननु पशुपतेः तत्र भावी समग्रः इति पदविभागः। यक्षः मेघं वदन् अस्ति, भवान् यदा हिमालयं गच्छति तत्र यदा गच्छति भवान् कदाचित् शिवः ताण्डव नृत्यं कर्तुमपि सन्नद्धः भवेत्। तस्य निमित्तं आर्केस्ट्रा इति यद् वदामः तस्य पूर्णा व्यवस्था करणीया। तत्र किं किं भवति इति चेत् वेणुवाद्यं भवति, तथैव साक्षात् गानं वोकल संगीतं भवति, तथैव मृदङ्गस्य वादनं भवति, तत्सर्वमपि भवेत्। कथं भवेत् इति चेत् वदति, तत्र हिमालये कीचकाः भवन्ति। कीचकाः नाम वेणवः, वेणुवृक्षाः। ये च वेणवः अन्तः गतस्य वायोः कारणतः शब्दं कुर्वन्ति, ते उच्यन्ते कीचकाः। कीचकाः वेणवस्युस्ते ये स्वनन्त्यनिलोद्धताः इति अमरकोशः। अन्तः प्रविष्टस्य अनिलस्य कारणतः ये शब्दं कुर्वन्ति ते कथ्यन्ते कीचकाः। अतः इदानीम् अत्र हिमालये कीचकाः अनिलैः पूर्यमाणाः। अनिलः यदा अन्तः प्रविशति तदा अनिलैः पूर्यमाणाः कीचकाः मधुरं शब्दायन्ते। अतः वेणुवादनस्य व्यवस्था जाता। कीचकाः मधुरं शब्दायन्ते। तदनन्तरं संसक्ताभिः किन्नरीभिः त्रिपुरविजयः गीयते। किन्नरस्त्रियः किन्नर्यः ताः किन्नर्यः तत्र आगत्य संसक्ताः भवन्ति, सम्मिलिताः भवन्ति। अतः संसक्ताभिः सम्मिलिताभिः किन्नरीभिः गीयते, गानं क्रियते। कस्य गानं क्रियते इति चेत् त्रिपुरविजयस्य गानं क्रियते। भगवान् रुद्रदेवः पूर्वं त्रिपुरमथनं कृतवान् आसीत्। त्रिपुरमथनस्य कथां ताः गायन्ति, त्रिपुरविजयस्य कथां गायन्ति। अतः संसक्ताभिः किन्नरीभिः
त्रिपुरविजयः गीयते। अतः वोकल संगीतस्य व्यवस्था जाता अस्ति। अनन्तरं यदि भवान् कंदरेषु ध्वनिं करोति चेत्, कंदरेषु हिमालयस्य कंदरेषु दरीषु भवान् ध्वनिं करोति चेत् सच ध्वनिः कीदृशः भवति इति चेत् निर्ह्रादि मुरजः इव भवति। निर्ह्रादि, निर्ह्रादः शब्दः, शब्दं कुर्वन् मुरजः इव, शब्दं कुर्वन् मृदङ्गः इव भवति चेत् ते ध्वनिः, कंदरेषु ते ध्वनिः निर्ह्रादि मुरजः भवति चेत् तदा पशुपतेः समग्रः संगीतार्थः भावी खलु। संपूर्णं संगीत प्रयोजनं यदस्ति तत् सम्पादितं भवति खलु। तदर्थम् एतादृशी व्यवस्थां करोतु। अनिलैः पूर्यमाणाः कीचकाः शब्दायन्ते, संसक्ताभिः किन्नरीभिः त्रिपुरविजयः गीयते। तथैव कंदरेषु ते ध्वनिः निर्ह्रादि मुरजः इव स्यात् चेत् तदा पशुपतेः समग्रः अपि संगीतार्थः भावी ननु, भावी नाम भविष्यति, एवं भविष्यति खलु इति अस्य श्लोकस्य तात्पर्यम्। ततः अग्रिमः श्लोकः अस्ति। गत्वा चोर्ध्वं दशमुखभुजोच्छ्वासितप्रस्थसन्धेः कैलासस्य त्रिदशवनिता दर्पणस्यातिथिस्याः शृङ्गोच्छ्रायैः कुमुदविशदैः यो वितथ्य स्थितः कम् राशीभूतः प्रतिदिनमिव त्र्यम्बकस्याट्टहासः। गत्वा च ऊर्ध्वं दशमुखभुजोच्छ्वासितप्रस्थसन्धेः कैलासस्य त्रिदशवनिता दर्पणस्य अतिथिः स्याः। शृङ्गोच्छ्रायैः कुमुदविशदैः यः वितत्य स्थितः खं राशीभूतः प्रतिदिनम् इव त्र्यम्बकस्य अट्टहासः। मध्ये एकः श्लोकः परित्यक्तः अस्ति। हिमालयस्य आरम्भानन्तरं मध्ये क्रौञ्चबिलम् इति किञ्चिदस्ति। तत्प्रविश्य ततः अग्रे गच्छतु। कुत्र गच्छतु इति चेत् कैलासपर्वतं गच्छतु। कैलासपर्वतं गत्वा भवान् कैलासस्य अतिथिः भवतु इति अस्मिन् श्लोके वदति कविः। गत्वा चोर्ध्वं, ततः क्रौञ्चबिलात् अनन्तरम् ऊर्ध्वं गत्वा, उपरि उपरि गत्वा कैलासस्य अतिथिः स्याः। तदनन्तरं कैलासपर्वतः अस्ति। भवान् कैलासपर्वतस्य अतिथिः स्यात्, भवतु, अतिथिः भवतु। स च कैलासपर्वतः कीदृशः इति चेत् दशमुखभुजोच्छ्वासितप्रस्थसन्धेः। तस्य कैलासपर्वतस्य प्रस्थसन्धयः ये सन्ति, सानुसन्धयः, शरीरस्य सन्धयः भवन्ति, तदेव कैलासपर्वतस्य ये सन्धयः सन्ति, प्रस्थसन्धयः ये सन्ति, ते सर्वेपि दशमुखस्य भुजैः उच्छ्वासिताः। दशमुखः रावणः, रावणस्य भुजैः एते सर्वेपि सन्धयः कदाचित् उच्छ्वासिताः, विश्लेषिताः। कथां जानीमः वयं। रावणः शिवमुद्दिश्य तपः आचरितवान्।
शिवः प्रत्यक्षः नाभवत्, रावणस्य कोपः आगतः, तदा सः किं कृतवान् इति चेत् कैलासपर्वतमेव उद्धर्तुम् इच्छुकः सन् मध्ये हस्तं प्रवेशितवान्, हस्तान् प्रवेशितवान्। रावणस्य 20 हस्ताः। अतः भुजान् यदा मध्ये प्रवेशितवान् तदा कैलासपर्वतस्य प्रस्थसन्धयः सानुसन्धयः सर्वेपि विश्लेषिताः अभवन्। अतः दशमुखभुजोच्छ्वासित प्रस्थसन्धिः अस्ति कैलासः। तादृशस्य कैलासस्य पुनः एकं विशेषणमस्ति। एषः कैलासपर्वतः कीदृशः इति चेत् 13 वनिता दर्पणः। 13 वनिताः देवललनाः, देवस्त्रियः याः सन्ति ताः अलङ्कारादिकं सर्वमपि कृत्वा कथमस्ति अलङ्कारादिकम् इति द्रष्टुं कैलासे स्वबिम्बं पश्यन्ति। अतः सः कैलासः 13 वनिता दर्पणः अस्ति। तादृशस्य कैलासस्य अतिथिः स्याः। पुनः विशेषणमस्ति, स च कैलासः कुमुदविशदैः शृङ्गोच्छ्रायैः खं वितत्य स्थितः अस्ति। स च कैलासपर्वतः कुमुदविशदैः, विशदशब्दस्य अत्र अर्थः स्वच्छः इत्यर्थः। कुमुदविशदैः, कुमुदपुष्पम् इव स्वच्छानि यानि सन्ति तादृशानि शृङ्गोच्छ्रायाणि, शिखराणाम् औन्नत्यानि। अतः शृङ्गोच्छ्रायैः शिखरोन्नत्यैः कीदृशैः? कुमुदविशदैः, कुमुदवत् स्वच्छैः शिखरौन्नत्यैः सः कैलासपर्वतः खं वितत्य स्थितः। खं नाम आकाशं, वितत्य व्याप्य स्थितः अस्ति। कैलासपर्वतः आत्मनः व्याप्तिम् आकाशपर्यन्तं नीतवान् अस्ति। अतः खं वितत्य स्थितः अस्ति सः कैलासः। अन्ते पुनः वदति, स च कैलासः राशीभूतः प्रतिदिनमिव त्र्यम्बकस्य अट्टहासः। सः कथमस्ति इति चेत् त्र्यम्बकः, भगवान् शिवः अट्टहासं करोति, उच्चैः हसति। अट्टहासः, अट्टहासस्य वर्णः कः इति चेत् श्वेतवर्णः। अस्माकं काव्यप्रपञ्चे कविसमयः इत्यस्ति। हासस्य वर्णः भवति, सः वर्णः अत्यन्तं श्वेतः भवति। अतः त्र्यम्बकस्य अट्टहासः, प्रतिदिनं कृतः अट्टहासः आगत्य आगत्य राशीभूतः इव। अतः प्रतिदिनं राशीभूतः त्र्यम्बकस्य अट्टहासः इव दृश्यते कैलासपर्वतः। तादृशस्य कैलासपर्वतस्य त्वम् अतिथिः स्याः। अन्वयः तर्हि ऊर्ध्वं गत्वा दशमुखभुजोच्छ्वासित प्रस्थसन्धेः 13 वनिता दर्पणस्य कैलासस्य अतिथिः स्याः। कुमुदविशदैः शृङ्गोच्छ्रायैः यः कं वितत्य स्थितः अस्ति, यश्च प्रतिदिनं राशीभूतः त्र्यम्बकस्य अट्टहासः इव अस्ति, तादृशं कैलासं गत्वा तस्य अतिथिः स्याः त्वम् इति अस्य श्लोकस्य अर्थः। ततः अग्रिमः श्लोकः अस्ति, हित्वा तस्मिन् भुजगवलयं शम्भुना दत्तहस्ता क्रीडाशैले यदि च विचरेत् पादचारेण गौरी भङ्गी भक्त्या विरचित वपुः
संभितान्तर्जलौघः सोपानत्वं कुरुमणितटारोहणायाग्रयायी हित्वा तस्मिन् भुजगवलयं शंभुना दत्तहस्ता क्रीडाशैले यदि च विचरेत् पादचारेण गौरी भंगी भक्त्या विरचित वपुः स्तंभितांतर्जलौघः सोपानत्वं कुरु मणितटारोहणाय अग्रयायी। अग्रे वदति भवान् कैलासपर्वतं प्रति गच्छति। कैलासपर्वतः इत्युक्ते ईश्वरस्यैव तत्र गृहमस्ति, तस्य वासः तत्रैव। तस्य पर्वतस्य कस्मिंश्चित् भागे सः भगवान् शङ्करः इदानीं वाकिंग कुर्वन् स्यात्। सः एकः एव न, पत्न्या सहितः गौरी तत्र कदाचित् पादचारेण गच्छन्ती स्यात्। कुत्र इति चेत् तस्य पर्वतस्य मध्ये कुत्रचित् क्रीडाशैले, क्रीडार्थं कल्पितः पर्वतः क्रीडाशैलम् इति कथ्यते। तक्रीडाशैले कदाचित् गौरी पादचारेण विचरन्ती स्यात्। यदि तत्र गौरी पादचारेण विचरेत्, संचारं कुर्यात्, एका एव न, पर्वतस्य उच्चावचाः भागाः भवन्ति, अतः कुत्रचित् पतेयम् इति तस्याः भीतिः भवति। तदर्थं सा पत्युः साहाय्यम् इच्छति। तदा भगवान् रुद्रः किं करोति इति चेत् तस्यै हस्तं ददाति, आलम्बनार्थं सः हस्तं ददाति। किन्तु तस्य हस्ते किमस्ति इति चेत् भुजगवलयः अस्ति, कंकणरूपेण सर्पः अस्ति। तादृशं हस्तं यदि सः अग्रे करोति स्प्रष्टुं गौरी भयम् अनुभवति। अतः शङ्करः किं करोति इति चेत् तादृशं भुजगवलयं तत्र परित्यज्य हित्वा भुजगवलयं सर्परूपं कंकणं यदस्ति तद् कंकणं सः परित्यज्य शंभुः इदानीं पार्वत्यै दत्तहस्तः भवति। अतः एषा गौरी दत्तहस्ता भवति। दत्तः हस्तः यस्यै सा दत्तहस्ता। अतः सा इदानीं तस्यै हस्तं दत्तवान् अस्ति। एवं यदि सा तत्र चरन्ती भवति, पत्युः हस्तालम्बनं गृहीत्वा सा तत्र चलनं कुर्वती भवति चेत् किञ्चित् कालं चलेत्, अनन्तरं सा कुत्रचित् गत्वा उपविश्येत् किल। कुत्र गच्छेत् अग्रे इति चेत् अनन्तरं मणितटारोहणं कर्तुम् इच्छेत्। कुत्रचित् तत्र मणितटम् अस्ति, तादृशं किञ्चित् पर्वतस्य कश्चन भागः, अतीव सुन्दरः भागः, वेदिका निर्मिता अस्ति इति चिन्त्यताम्। मणितटारोहणं सा कर्तुम् इच्छति, किन्तु तत्र आरोहणं कष्टं। तदर्थं भवान् किं करोतु इति चेत् भवान् तत्र गत्वा तस्याः सोपानत्वं प्राप्नोतु। अग्रगायी भूत्वा, अग्रयायी भूत्वा, भवानेव अग्रे गत्वा अग्रगामी भूत्वा मणितटारोहणार्थं भवान् तस्याः सोपानत्वं प्राप्नोतु। यथा सोपानानि कल्पितानि भवन्ति तथा भवतः शरीरं कृत्वा तत्र तिष्ठतु। किन्तु एषः कीदृशः अस्ति? मेघः। मेघस्य उपरि पादस्थापनं कुर्मः चेत् पादः न तिष्ठति खलु। तदर्थं वदति स्तम्भितान्तर्जलौघः। भवतः अन्तः जलौघः अस्ति, जलप्रवाहः अस्ति।
सः जलौघः प्रवहन् भवति चेत् तदुपरि पादं स्थापयति चेत् पादः न तिष्ठति। तदर्थं किं करणीयम् इति चेत् तद् स्तम्भितं कृत्वा घनरूपं प्रापय्य स्तम्भितान्तर्जलौघः भूत्वा भवान् भङ्गीभक्त्या विरचिततनुः भूत्वा, भङ्गीभक्त्या नाम पर्वणां रचनया इति व्याख्याने लिखितमस्ति। पर्वणां रचना नाम द्वयोः भागयोः मध्यभागः पर्व इति वदति। सोपानं भवेत् चेत् एकं सोपानं, द्वितीयं सोपानं, मध्ये मध्ये पर्व भवति। तादृश पर्वरचनया भङ्गीभक्त्या पर्वरचनया विरचित वपुः। भवतः वपुः विरचय्य शरीरम् एवं प्रकारेण भवान् तत्र कृत्वा तत्र गत्वा सोपानत्वं प्राप्नोतु इत्युक्ते अस्य यक्षस्य शङ्करस्य विषये पार्वत्याः विषये कीदृशी श्रद्धा अस्ति। अतः सः मेघमुद्दिश्य वदन्नस्ति भवता एवं करणीयम्। भवतः गमनसमये कदाचित् गौरी तत्र भगवतः शङ्करस्य साहाय्यं स्वीकृत्य पादचारेण चरन्ती भवेत्। भवन्ती अस्ति चेत्, सा तथा चलन्ती अस्ति चेत् अग्रे मणितटारोहणं कर्तुम् इच्छेत्। तत्र गमनसमये भवान् अग्रयायी भूत्वा शरीरस्य किञ्चिदिव परिवर्तनं कृत्वा स्तम्भितार्द्रजलौघः भूत्वा भङ्गीभक्त्या तिष्ठेत् इति वदन्नस्ति। तर्हि तस्मिन् कैलासशिखरे भुजगवलयं हित्वा शंभुना दत्तहस्ता सती गौरी क्रीडाशैले यदि पादचारेण विचरेत् तर्हि भवान् अथवा त्वं भङ्गीभक्त्या विरचित वपुः स्तम्भितान्तर्जलौघः मणितटारोहणाय अग्रयायी भूत्वा मणितटारोहणाय सोपानत्वं कुरु, सोपानरूपेण भवान् आचरतु इति अस्य श्लोकस्य अर्थः। ततः अग्रिमः श्लोकः अस्ति तस्योत्सङ्गे प्रणयिनैव स्रस्तगङ्गादुकूलां न त्वं दृष्ट्वा न पुनरलकां ज्ञास्यसे कामचारिन् यावः काले वहति सलिलोद्गारमुच्चैर्विमाना मुक्ताजालग्रथितमलकं कामिनीवाभ्रवृन्दम्। तस्य उत्संगे प्रणयिनः इव स्रस्तगङ्गादुकूलां न त्वं दृष्ट्वा न च पुनः अलकां ज्ञास्यसे कामचारिन् या वह काले वहति सलिलोद्गारम् उच्चैः विमाना मुक्ताजालग्रथितम् अलकं कामिनी इव अभ्रवृन्दम् इति पदविभागः। एवं गत्वा कैलासपर्वतमपि भवान् आरोहतु। कैलासपर्वतस्य पार्श्वे एव अस्ति, कैलासपर्वतस्य उत्सङ्गे एव अस्ति। उत्सङ्गः नाम अङ्कः, उत्सङ्गः। तस्य उत्सङ्गे कैलासपर्वतस्य उत्सङ्गे एव अलकानगरी अस्ति। अतः ताम् अलकानगरीं भवान् दृष्ट्वा न ज्ञास्यसे इति न, अलकानगरं दृष्ट्वा भवान् अभिज्ञानं न प्राप्नोति इति न। द्विवारं नकारस्य प्रयोगः अस्ति। इत्युक्ते अवश्यं ज्ञास्यति एव भवान्। कैलासपर्वतं गत्वा तस्य उत्सङ्गे अलकानगरीं पश्यति चेत् भवान् न ज्ञातुं शक्नोति इति न,
नाम अवश्यं ज्ञातुं शक्नोति एव। सा च अलका कैलासस्य उत्संगे कथं स्थिता अस्ति इति चेत् प्रणयिनः उत्संगे स्थिता काचित् प्रणयिनी इव अस्ति। कश्चन प्रणयी अस्ति, जनः अस्ति, तस्य उत्संगे काचित् नायिका उपविष्टा अस्ति, स्थिता अस्ति। तस्याः प्रेम कारणतः दुकूलं यद् स्रष्टमस्ति तदपि सा न ज्ञातवतीव। तद्वत् इदानीमत्र अलकायां गंगा नदी अस्ति। गंगा एव तस्याः अलकायाः दुकूलम् अस्ति। तद् दुकूलं किञ्चिदिव स्रष्टमस्ति। अतः गंगारूप दुकूलं स्रष्टमस्ति। तथा स्रष्टगंगादुकूला अलका, सा च अलका प्रणयिनी अस्ति। तादृशीम् अलकां प्रणयिनः उत्संगे उपविष्टां, प्रियकरस्य अंके उपविष्टां प्रणयिनीं ताम् अलकां दृष्ट्वा भवान् न ज्ञास्यसे इति न, अवश्यं ज्ञातुं शक्नोषि एव त्वम्। किमर्थम् इति चेत् अत्र एकं संबोधनं कृतमस्ति। भवान् अस्ति कामचारी, कामं चरितुं शक्नोति, यदा कदापि यत्र कुत्रापि गन्तुं शक्नोति। तन्नाम भवान् पूर्वमपि तत्र गतवान्, दृष्टवान् अपि अस्ति। अतः इदानीं पुनः दर्शनेन अवश्यं ज्ञातुं शक्नोति एव। संबोधनं हे कामचारिन्, हे मेघा, तस्य हिमालयस्य उत्संगे प्रणयिनः उत्संगे इव स्रष्टगंगादुकूलम् अलकां दृष्ट्वा ज्ञास्यसे न ज्ञास्यसे इति न। कथम् इति चेत् यावः काले वहति सलिलोद्गारमुच्चैर्विमाना मुक्ताजालग्रथितमलकं कामिनीव अभ्रवृन्दम्। सा च अलका किं करोति इति चेत् अभ्रवृन्दं वहति। वह काले इत्यस्ति, वह नाम युष्माकं काले, मेघानां कालः इत्युक्ते प्रायः वर्षाकाले, वर्षाकालस्य आरम्भकाले, वह काले सलिलोद्गारम् अभ्रवृन्दं वहति। सलिलम् उद्गिरन्ति नाम जलं बहिः निस्सारयन्ति। तादृशः अभ्रवृन्दः, मेघानां समूहः, मेघसमूहं सा अलका नगरी भवतां काले सा वहति। कीदृशी अलका इति चेत् उच्चैर्विमाना, यत्र विमानानि सन्ति। तत्र विमानशब्दस्य अर्थः अस्ति सप्त अट्टात्मकं भवनं विमानम् इति कथ्यते। अतः अलकायां तादृशानि बहूनि भवनानि सन्ति। अतः उच्चैर्विमाना, यत्र उन्नतानि भवनानि, सप्त अट्टात्मकानि भवनानि सन्ति, तादृशी अलका वहति, अभ्रवृन्दं वहति। कथं वहति इति चेत् मुक्ताजालग्रथितम् अलकं कामिनी इव। काचित् कामिनी अलकं वहति। अलकं नाम अलकास्तु चूर्णकुन्तलाः, चूर्णकेशाः अलकाः सन्ति। ते च मुक्ताजालेन ग्रथिताः भवन्ति चेत्, मुक्तामणीनां जालमस्ति, तैः ग्रथितं भवति चेत्, अतः मुक्ताजालग्रथितम् अलकं काचित् कामिनी यथा वहति, तद्वत् एषा अलका नगरी सलिलोद्गारम् अभ्रवृन्दं वहति। पूर्वमपि भवता तत्र गतमस्ति। अतः भवान् ताम् अलका नगरीं ज्ञात्वा परिचयं न प्राप्नोति इति न, अवश्यं प्राप्नोति एव। तस्य उत्संगे, प्रणयिनः उत्संगे इव स्रष्टगंगादुकूलाम् अलकां दृष्ट्वा त्वं न ज्ञास्यसे इति न, हे कामचारिन् इति संबोधनम्।
या च अलकानगरी सलिलोद्ग उच्चैः विमाना अलकानगरी सलिलोद्गारम् अभ्रवृन्दम् मुक्ताजालग्रथितम् अलकं कामिनी इव वहति ताम् अलकां भवान् ज्ञातुं शक्नोति इति तात्पर्यम्। एतावता अलकानगरपर्यन्तं गमनम् उक्तम् अभवत्। तस्मात् कारणात् अत्र पूर्वमेघः समाप्तः भवति। एषः आसीत् पूर्वमेघस्य अन्तिमः